रूपेणैव सर्वेषां धूमवताम् अग्निमत्वम् अवगतम्। सर्वेषां धूमवताम् अग्निमत्वम् अवगतं चेत् तर्हि पर्वतेऽपि वह्निः अवगत एव। वह्निः किमर्थं पर्वते साधनीयः इति प्रश्नः कृतः। तत्र समाधत्ते सामान्य विशेष भेदात् यत्र यत्र धूमः तत्र वह्निः इति सामान्यतः सर्वेषु धूमवत्सु वह्निः अवगतः। सामान्येन हि धूमवताम् अग्निमत्ता अवगता। पर्वतादेस्तु देशविशेषस्य स्वरूपमपि प्राग् अनवगतं नतराम् अग्निमत्वम्। अयं नूतनः विषयः। पर्वतादेः देशविशेषस्य स्वरूपमपि प्राग् अनवगतं। पर्वतोऽपि नावगतः, तस्य अग्निमत्वमपि नावगतम् इति वदति। तत्र किं पर्वतः पूर्वं अनेन न ज्ञातो वा? पर्वतः एव अनेन न ज्ञातो वा इति चेत् अस्य अभिप्रायः पर्वतादेः देशविशेषस्य स्वरूपमपि प्राग् अनवगतम् इति वदति किल। तस्य अभिप्रायः कः इति चेत् केषुचित् स्थलेषु इति अभिप्रायः। तदेव अत्र उपरि वदति। यस्तु अवगतमेवेति मन्यते तेन पर्वतस्वरूपमेव तावत् अप्राप्तं पर्वत असमीपस्थैः केन प्रमाणेन अवगतम् इति वक्तव्यम्। तत्र पर्वतः पूर्वं तु अवगतः किल। पूर्वमेव पर्वतः अवगतः, वह्निरपि अवगतः। यत्र यत्र धूमः तत्र वह्निरिति पर्वते वह्निमत्वमपि अवगतमेव। पर्वते वह्निमत्वमपि अवगतमेव। यस्तु अवगतमेवेति मन्यते तेन पर्वतस्वरूपमेव तावत् अप्राप्तम्। तेन पर्वतस्वरूपमेव अप्राप्तं नाम सः कदाचिदपि इमं पर्वतं प्रति न गतवान्। पूर्वं कदापि इमं पर्वतं प्रति न गतवान्। तादृशस्थले पर्वत असमीपस्थैः केन प्रमाणेन अवगतं। पर्वतः यत्र कुत्रापि अस्ति, अयं तु कुत्रचित् अस्ति, दूरे अस्ति। पर्वत असमीपस्थः अयं। तेन पुरुषेण केन प्रमाणेन पर्वतस्वरूपम् अवगतम् इति वक्तव्यम्। न प्रत्यक्षेण नान्येन प्रमाणेन प्रत्यक्षेण अवगतम् इति न वक्तव्यम्। अन्येन प्रमाणेन अवगतम् इत्यपि न वक्तव्यम्। प्रत्यक्षेण न भवति, नान्येन प्रमाणेन इत्यपि वदति। तत्र प्रश्नः प्रत्यक्षं तु न भवितुमर्हति। अयं पर्वत असमीपस्थः, प्रत्यक्षं प्रमाणं न भवति। अन्येन प्रमाणेन अवगन्तव्यं चेत् किं तत् अन्यत् प्रमाणं? न च अनवगत पर्वतः तस्य अग्निमत्ताम् अवधारयितुम् अलम् नाम समर्थः। यः पुरुषः अनवगत पर्वतं नावगतवान् तस्य अग्निमत्ता कथम् अवधार्यते इति। यदि च इदानीन्तनं पर्वतस्य अग्निमत्वं प्रागेव अवगतं स्यात् ततः अग्न्यर्थी विनैव धूमदर्शनेन अग्नेये पर्वतम् आरोहेत्। इदानीन्तनं पर्वतस्य अग्निमत्वं प्रागेव अवगतं स्यात्। पर्वतस्य अग्निमत्वं यत् इदानीन्तनम् उच्यते तत् पूर्वमेव अवगतं भवति। तर्हि अग्न्यर्थी पुरुषः धूमम् अदृष्ट्वापि अग्न्यर्थं पर्वतम् आरोहेत्। धूमदर्शनेन किल अग्नि अनुमानम् इति स्वीक्रियते। अग्निमत्वं पूर्वमेव पर्वते अवगतं चेत् धूमदर्शनं विनापि अग्न्यर्थी पुरुषः पर्वतं प्रति गच्छेत्। प्रागेव अवगतं स्यात् इत्युक्ते किमर्थः? प्रागेव अवगतं स्यात्, न पूर्वमेव अवगतं स्यात्। यत्र यत्र धूमः तत्र वह्निः इति ग्रहणकाले एव पर्वतेऽपि वह्निमत्वम् इदानीं यद् वह्निमत्वम् उच्यते तद् वह्निमत्वं पूर्वमेव अवगतम् इति यदि वदति तर्हि इदानीं विषयः कः? पर्वतः वह्निमान् इति अनुमितिः अपेक्षिता इति वदति। न अपेक्षिता। यत्र यत्र धूमः तत्र वह्निः इति व्याप्तिज्ञानेनैव, अनुमितिरूपेण व्याप्तिज्ञानेनैव पर्वतेऽपि वह्निमत्वम् अवगतं। किमर्थं पुनः पर्वतो वह्निमान् इति अनुमितेः आवश्यकता इति प्रश्नः। यदि च इदानीन्तनं पर्वतस्य अग्निमत्वं प्रागेव अवगतं स्यात् ततः अग्न्यर्थी विनैव धूमदर्शनेन, अग्न्यर्थी पुरुषः धूमदर्शनं विनैव अयम् अग्निम् अर्थयते। तत्र पर्वते अग्निमत्वं तेन पूर्वमेव ज्ञातं।
तर्हि धूमदर्शने सत्येव सः अग्न्यर्थम् आरोहेत् इति कुतः? पूर्वं कथम् अवगतं? पूर्वमपि व्याप्तिज्ञानेनैव अवगतं। व्याप्तिज्ञानेन अवगतं भो, व्याप्तिज्ञानेन अवगतिः अस्ति। परन्तु अत्र धूमदर्शनेन विनैव धूमदर्शनेन इति कथम् आगच्छति? तदा वदामि, यत्र यत्र धूमः तत्र वह्निः इति व्याप्तिदर्शनम् अस्ति। तत्रैव अस्मिन् पर्वते वह्निमत्वमपि ज्ञातम् इति मन्यताम्। अस्मिन् पर्वते वह्निमत्वमपि तथैव ज्ञातम् इति मन्यताम्। तर्हि इदानीं तत्र प्रक्रिया कथं वर्तते? एतत् पर्वतस्य सविधे आगच्छति, धूमं पश्यति, अग्निं जानाति, अग्न्यर्थं पर्वतम् आरोहति। अयमेव किल क्रमः वर्तते। पूर्वमेव यदि अग्निः अत्र अस्ति इति ज्ञातः, पूर्वमेव अग्निः अस्तित्वेन यदि ज्ञातः, तर्हि धूमदर्शनस्य का आवश्यकता पुनः? पर्वते अग्निः अस्ति इति पूर्वे अग्न्यर्थं किल धूमः द्रष्टव्यः। न हि अग्न्यर्थिनः अवगते अग्नौ धूमदर्शनेन अर्थः कश्चित्। तत्र अग्न्यर्थी पुरुषः, तस्य अग्नौ धूमदर्शनेन कश्चित् अर्थः नास्ति। अग्निस्तु ज्ञातः, अयम् अग्न्यर्थी। अग्निग्रहणार्थं पर्वतं सः आरोहति, अग्निग्रहणार्थं पर्वतम् आरोहति। तस्य धूमदर्शनेन अर्थः कश्चित् नास्ति। अर्थो नाम फलं। किञ्च धूमोपलक्षितस्य पर्वतादिदेशविशेषस्य अग्निसम्बन्धः अवगतः इति वदता धूमसम्बन्धोऽपि अवगत इति वक्तव्यम्। न हि अज्ञातसम्बन्धम् उपलक्षणम् उपलक्ष्यम् उपलक्षयितुं क्षमम्। किञ्च धूमोपलक्षित पर्वतादिदेशविशेषस्य पर्वत तत्र पर्वतः इत्युच्यते किल, सः धूमोपलक्षितः देशः। धूमोपलक्षितः देशः नाम धूमवत्वेन ज्ञातो देशः। तस्य नाम धूमोपलक्षितस्य धूमवतः पर्वतादिदेशविशेषस्य अग्निसम्बन्धः अवगतः इति भवता उच्यते किल। तत्र धूमसम्बन्धः अवगतः इति वक्तव्यम्। पर्वते धूमसम्बन्धः अवगतः इति वक्तव्यम्। नाम उपलक्षणम् उपलक्ष्यम् उपलक्षयति चेत् सम्बन्धः अपेक्षितः। आ सम्बन्धः ज्ञातव्यः। पश्यतु, काकेन देवदत्तगृहम् उपलक्ष्यते। काकस्य देवदत्त गृहस्य कश्चित् सम्बन्धः अपेक्षितः किल। काकः तावत् यत्र कुत्रापि अस्ति चेत् तेन काकेन देवदत्तस्य गृहम् इति उपलक्षयितुं शक्यते वा? अवगतं वा न वा? न हि अज्ञातसम्बन्धम् उपलक्षणम् उपलक्ष्यम् उपलक्षयितुं क्षमम्। अज्ञातसम्बन्धम् इति पदमस्ति किल, इदं तु अद्वैतिनां बहु अपेक्षितमस्ति। अद्वैतिनः विशेषणम् उपलक्षणम् इति द्वयम् उक्त्वा तदपेक्षया अतिरिक्तम् उपाधिं वदन्ति। तत्र भेदः ज्ञातव्यः। अयं भेदः अज्ञातसम्बन्धः इति शब्देन अत्र प्रतिपादितः वर्तते। विशेषणं तावत् वर्तते, उपलक्षणं तावत् कार्ये ज्ञाप्य प्रतीतौ अनन्तर्गतं भवति। विशेषणं कार्यान्वितत्वे सति व्यावर्तकत्वं, कार्यान्वितत्वे सति व्यावर्तकत्वं, वर्तमानत्वे सति व्यावर्तकत्वं विशेषणत्वं। उपलक्षणे वर्तमानत्वं नापेक्षते। न वर्तमानत्वं नापेक्षते। अविद्यमानं सतु व्यावर्तकं, विद्यमानं सतु व्यावर्तकम्। उपाधिस्थले कश्चन विशेषः वर्तते। कार्य अनन्वितत्वे, कार्य अनन्वितत्वं भवति, परन्तु विद्यमानत्वम् अपेक्षितम्। अखण्डाकारवृत्त्युपहितं चैतन्यम् इति वदामः किल। सर्वं तु ज्ञातव्यम्। अथ देशसामान्यस्य धूमेन उपलक्षणं न देशविशेषस्य। तत्र वदति पर्वते धूमस्य सम्बन्धम् अयं यदि न जानाति तर्हि धूमवती वह्निमत्वं ज्ञातम् इति भवता वक्तुमेव न शक्यते इत्युक्तं। सः वदति धूमः पर्वतस्य न उपलक्षणं, देशमात्रस्य उपलक्षणं। मात्रशब्दः कृत्स्नार्थकः। धूमः पर्वतस्यैव उपलक्षणमिति नास्ति। अग्निमतां देशानां धूमः उपलक्षणम् इति चेत् ततः अग्निमत्वमपि तन्मात्रस्य अवगतं न देशविशेषस्य। तर्हि अग्निमत्वमपि पर्वतस्य नावगतं, देशसामान्यस्य अवगतं। तर्हि पर्वते वह्निमत्वं कुत्र ज्ञातं? पर्वते वह्निमत्वं पूर्वमेव ज्ञातम् इति भवान् वदति किल। यत्र यत्र धूमः तत्र वह्निः इत्यनेन देशसामान्यस्य धूमवत्वं ज्ञातं, पर्वतस्य धूमवत्वं न ज्ञातम् इत्युक्तौ सत्यं।
देशसामान्यस्य वह्निमत्वं ज्ञातं पर्वतस्य विशेषरूपेण वह्निमत्वं न ज्ञातम् अवगतं वा अतः लिङ्गलिङ्गिनोः अविशेषात् लिङ्गस्यैव देशकालातिरेकः न लिङ्गिनः इति प्रलापमात्रं तत्र लिङ्गलिङ्गिनोः अविशेषात् लिङ्गं धूमः लिङ्गी वह्निः उभयोरपि पर्वतसम्बन्धः पूर्वमेव ज्ञातश्चेत् धूमदर्शनं विनापि अग्न्यर्थी यत्र यत्र धूमः तत्र वह्निः इति ज्ञातं चेत् पर्वते अग्न्यर्थम् आरोहेत् न धूमवत्वं विशेषरूपेण पर्वते पर्वतत्वेन रूपेण पर्वते धूमवत्वं न ज्ञातं धूमवत्वं तत्र किं भवति सामान्येन धूमवत्वेन रूपेण धूमवन्तः ज्ञाताः इति भवान् पर्वतत्वेन रूपेण धूमवान् न ज्ञातः इति चेत् तर्हि पर्वतत्वेन रूपेण वह्निरपि न ज्ञातः पर्वतत्वेन रूपेण पर्वते वह्निरपि न ज्ञातः तर्हि किं भवति न ज्ञातश्चेत् पर्वतत्वेन रूपेण पर्वते वह्निज्ञानार्थम् अनुमतिः अपेक्षिता लिङ्गस्यैव देशकालातिरेकः लिङ्गस्यैव देशकाल अतिरेकः अतिरेको नाम देशसामान्यसम्बन्धः देशकाल अतिरेकः नाम देशः नाम अयं पर्वतदेशः पर्वतदेशव्यतिरिक्तदेशेपि लिङ्गं सामान्यतः अवगतम् इति भवान् यदि वदति चेत् लिङ्गी अपि तथैव इति तर्हि पर्वतत्वेन रूपेण पर्वते वह्नित्वेन रूपेण वह्नेः ज्ञानार्थम् अनुमतिः अन्या अपेक्षिता इति वदति अपि च यत्र अग्निन्धनसंयोगः तत्र धूमः इत्यनेन धूमोऽपि अवगत एवेति न किञ्चित् अपि अवगन्तव्यम् अवशिष्यते धूमज्ञानेन इत्यलं बालजल्पितेन अनन्तरम् उच्यते सर्वं प्राभाकरमतखण्डनं प्राभाकराः व्याप्तिग्रहणानन्तरं पुनः अनुमतिः नापेक्षिता इति वदन्ति तत्र वदति यदि च अवगतमेव अनुमानेन अवगम्यते ततः पूर्वम् अपि च यत्र अग्निन्धनसंयोगः अग्नेः इन्धनस्य संयोगः यत्र वर्तते तत्र धूमः इति वर्तते तत्र इत्यनेन धूमोऽपि अवगतः एवेति तत्र वदति यत्र यत्र अग्निन्धनसंयोगः तत्र धूमः इति व्याप्तिज्ञानं यत्र पर्वते यत्र महानसे यत्र चत्वरे यत्र यत्र अग्निन्धनसंयोगः इन्धनं नाम तत्र प्राचीनकाले इन्धनं तु काष्ठमेव किल काष्ठसम्बन्धः भवति चेत् धूमः भवति अयोगोळके काष्ठसम्बन्धः नास्ति अत एव धूमो नास्ति तत्र इति एतेषां रीतिः भवन्तः अङ्गीकुर्वन्तु वा न अङ्गीकुर्वन्तु अन्यः विषयः नैयायिकानां रीति लौकिकविषये नैयायिकानां रीति तथैव वर्तते यत्र अग्निन्धनसंयोगः तत्र धूमः यत्र अग्निन्धनसंयोगः तत्र धूमः इत्यनेन धूमोऽपि अवगतः यत्र यत्र अग्निन्धनसंयोगः तत्र तत्र धूमः तत्र पर्वतोऽपि अन्तर्गतः किल अग्निन्धनसंयोग आश्रयत्वेन पर्वतोऽपि अन्तर्गतः किल तर्हि पर्वतोऽपि यदि अन्तर्गतः तर्हि किमर्थं धूमस्य दर्शनम् अपेक्षितं पर्वते धूमः दृष्ट एव परन्तु पर्वते धूमदर्शनं विना अयं पुरुषः पर्वतः वह्निमान् इति ज्ञानवान् न भवति इति सर्वेषां सिद्धं वदति अपि च यत्र अग्निन्धनसंयोगः तत्र धूम इति अनेन धूमोऽपि अवगतः एवेति न किञ्चिदपि अवगन्तव्यम् अवशिष्यते वह्निरपि अवगतः पर्वतः अपि पर्वते वह्निमत्वम् अवगतं धूमवत्वमपि अवगतम् अवशिष्यते धूमज्ञानेन अवगन्तव्यं किमपि नास्ति धूमज्ञानेन वह्निः अवगम्यते इति भवता वक्तव्यं धूमोऽपि ज्ञातः वह्निरपि ज्ञातः धूमज्ञानेन कर्तव्यं किम् अस्ति इति अलं बालजल्पितेन यदि च अवगतमेव अनुमानेन अवगम्यते ततः स्मरणमेव प्रमुषित तद्भावम् अनुमानज्ञानं स्यात् यदि अवगतमेव अनुमानेन अवगम्यते इति भवता उच्यते तत्र प्राभाकरः अवदत् प्रत्युत्पन्नलिङ्गज्ञानजन्यत्वात् संस्कारमात्रजन्यत्वं नास्ति अतः पर्वतो वन्यमान् इति अनुमितिः अनुभव एव स्मृतिर्न गृहीतग्राहिणी
पर्वतः वह्निमानित्यनिमितिः गृहीतग्राहिणी तथापि स्मृतिर्न यतः प्रत्युत्पन्नलिङ्गज्ञानजन्यत्वात् संस्कारमात्रजन्यं ज्ञानं हि स्मृतिः अवगतं वा न च प्रत्युत्पन्नकारण सः वदति ग्रन्थकारः प्रमुषित तद्भावम् अनुमानज्ञानं स्यात् प्रमुषित तद्भावं तत्ता तद्भावो नाम तत्ता तत्तांशः प्रमुषितः जातः प्रमुषितः नाम तद् दोषवशात् तत्तांशः अत्र न उल्लिख्यते इति यावत् न च प्रत्युत्पन्नकारणजत्वात् अस्मृतित्वं तदा सिद्धेः प्रत्युत्पन्नलिङ्गज्ञानरूपकारणजन्यत्वात् स्मृतित्वं नास्ति अनुभवत्वमेव अस्ति इत्युक्तौ असिद्धेः तथा नास्ति संबंधी दर्शनं हि सदृश दर्शनवत् संस्कारम् उद्बोधयेत् क्लुप्तं हि तत्र तस्य कारणत्वं संस्कारश्च उद्बोधितः स्मृतिं जनयति इत्यविवादं स्मृतेश्च प्रमोषः शुक्तिका रजतादिवेदनेषु क्लुप्त एव तत्र वदति लिङ्गज्ञानं कारणम् इत्येव असिद्धं लिङ्गज्ञानस्य कारणत्वमेव भवन्मतरीत्या अनावश्यकं लिङ्गज्ञानस्य कारणत्वं कुतः अनावश्यकम् इति चेत् पश्यतु सम्बन्धिदर्शनेन संस्कारः उद्बुद्धो भवति हस्तिनं हस्तिपकञ्च कश्चन पश्यति कावेर्यां हस्तिपकश्च दृष्टौ प्रातः स्नानकाले उभावपि दृष्टौ सायङ्काले तत्रैव तर्कवासल् इति अस्ति श्रीरङ्गे तत्र अयम् आपणार्थं गच्छति तत्र हस्तिपकः दृश्यते सोऽपि केनापि कारणेन तत्र आगतः अयं हस्तिपकः अस्ति कुत्र अस्ति हस्तिनः स्मरणं भवति एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकं तत्र सम्बन्धिदर्शनं हि सदृशदर्शनवत् संस्कारम् उद्बोधयेत् सम्बन्धिदर्शनं संस्कारम् उद्बोधयति सदृशदर्शनवत् सदृशादृष्टचिन्ताद्याः स्मृतिबीजस्य बोधकाः इति वाक्यं सदृश अदृष्टचिन्ताद्याः सदृशपदार्थं पश्यति सदृशपदार्थं पश्यति तस्य तादृशप्रतियोगिनः यः संस्कारः भवति सः संस्कारः उद्बुद्धः भवति अदृष्टवशादपि उद्बोधः भवति वयं केषाञ्चित् विषये चिन्तनमेव न कर्तव्यमिति चिन्तयामः स्मरणमेव कर्तुं नेच्छामः तेषां स्मरणम् आगच्छति किं कुर्मः अदृष्टवशात् अदृष्टमत्र पापम् अन्यदपि चिन्ताद्याः चिन्ता किं भवति सदृशचिन्ता इत्यपि वक्तुं शक्यते परन्तु चिन्ता पृथक् कश्चन विषयः अस्माभिः स्मर्तव्यश्चेत् अस्माभिः किं क्रियते एवमेव स्म चिन्ता क्रियते कथम् अत्र उपरितनवाक्यं न स्मर्यते पूर्वार्धम् आगतम् उत्तरार्धं नागतम् इति पुनः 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 चिन्ता क्रियते चेत् संस्कारः उद्बुद्धः भवति सदृशदर्शनं यथा संस्कारम् उद्बोधयति तथा सम्बन्धविशिष्टसम्बन्धिदर्शनं संस्कारम् उद्बोधयति परन्तु सम्बन्धविशिष्टसम्बन्धिदर्शनं केवल सम्बन्धिदर्शनं सम्बन्ध्यन्तरस्य संस्कारं न उद्बोधयति अयं पुरुषः हस्तिपकं पश्यति अयं हस्तिपकः अस्ति अनयोः सम्बन्धः कश्चन अस्ति इति अयं न जानाति इति मन्यतां तस्य दर्शनेन हस्तिनः स्मरणं तु न भवति किल अस्तिनः स्मरणं न भवति किल क्लुप्तं हि तत्र तस्य कारणत्वं क्लुप्तं हि तत्र तस्य कारणत्वं अस्तिनः तत्र सम्बन्धिज्ञदर्शनस्य सम्बन्ध्यन्तरविषयक संस्कार उद्बोधे कारणत्वं तु लोके क्लुप्तमेव अस्ति संस्कारः यदि उद्बोधितः स्मृतिं जनयति एतद् विवादः नास्ति स्मृतेश्च प्रमोषः शुक्तिकारजतादिषु क्लुप्त एव तद्रजतम् इति स्मृतिर्भवति वा रजतम् इत्येव स्मृतिर्भवति क्लुप्त एव तदेवं क्लुप्तेनैव मार्गेण धूमादग्निज्ञानोत्पत्तौ क्लुप्तेनैव मार्गेण धूमादग्निज्ञानं जायते चेत् को नाम अक्लुप्तं लिंगस्य लिंगिज्ञान हेतुत्वं कल्पयेत् तत्र को नाम अक्लुप्तं लिंगज्ञानस्य लिंगिज्ञान हेतुत्वं लिंगस्य लिंगिज्ञान हेतुत्वं लिंगिज्ञानं प्रति लिंगज्ञानं कारणम् इति को नाम कल्पयेत् किमर्थं कल्पनीयम् इति कल्पनायां वा यदि कल्प्यते शुक्तावपि रजतवेदनस्य अनुभवरूपत्वात् तदुपपत्तये दोषस्यैव अनुभवहेतुत्वं कल्पनीयम् यदि कल्प्यते
तदानीं शुक्तावपि रजतवेदनम् अनुभवरूपं भवतु। यदि स्मृतिस्थले अनुभवत्वं यदि स्मृतिस्थले अनुभवत्वं स्वीकरोति, स्मृतिमपि भवान् अनुभव इति यदि मन्यते तर्हि शुक्तिरजतस्थले रजतवेदनम् अस्ति किल, रजतवेदनम् अनुभवरूपं भवति। तदुपपत्तये दोषस्यैव अनुभवहेतुत्वं कल्पनीयं। दोषः एव अनुभवहेतुः भवतु। यः दोषः तत्तांश प्रमोषे हेतुः, यः दोषः तत्तांश प्रमोषे हेतुः इत्युच्यते। यः दोषः शुक्तित्व आग्रहणे हेतुः इति उच्यते, सः दोषः अनुभवं जनयति इति उच्यताम् इति। अत्र स्वारस्यमस्ति, पश्यतु। प्राभाकराः दोषस्य नूतनकार्यजनकत्वं न स्वीकुर्वन्ति। यते नैयायिकाः, भाट्टाः, अन्ये च अद्वैतिनः एतादृशा एव दोषस्य नूतनकार्यजनकत्वं स्वीकुर्वन्ति। प्राभाकरः अस्मिन् विषये समर्थः। ते वदन्ति दोषस्तु प्रतिबन्धं करोति, दोषः नूतनकार्यं करोति वा इति ते वदन्ति। एतत् सर्वं विचारणीयं। परन्तु एतेपि तत्र भाट्टादयः दोषस्यापि नूतनकार्यजनकत्वम् अस्ति तत्र उदाहरणं प्रदर्शयन्ति। एतत् सर्वं मया तत्र ख्यातिविचारे लिखितमस्ति पूर्वम्। अस्तु, इदानीं प्रकृतं पश्यामः। रजतस्य स्मरणं भवति इति भवतां मतं, तत्तांश प्रमोषः भवति, दोषवशात् शुक्तित्व अग्रहः भवति इति भवतां मतं। रजतस्यापि अनुभवः इति स्वीक्रियताम्। रजतस्यापि अनुभवः। संस्कारजन्यत्वे कथं रजतस्य अनुभवः इति भवान् पृच्छति चेत्, केवल संस्कारजन्यत्वं नास्ति किल, दोषोऽपि अस्ति किल। केवल संस्कारजन्यत्वं नास्ति, लिङ्गज्ञानमपि अस्ति। अतः पर्वतो वन्यमान् इति ज्ञानम् अनुभवः इति भवान् वदति। तर्हि केवल संस्कारः नास्ति, लिङ्गज्ञानं दोषोऽपि अस्ति। तर्हि रजतज्ञानस्य अनुभवत्वमेव आयातु। अकल्पने तु अत्रापि स्मृतिप्रमोषात् अप्रामाण्यमेव स्यात्। यदि तत्र अनुभवहेतुत्वं न स्वीकरोमि इति वदति भवान्, अत्रापि स्मृतिप्रमोषः स्वीक्रियताम्। पर्वतः तद्वन्यमान् इति अनुमितिः इति स्मृतिः स्यात्, तत्र तत्तांशस्य प्रमोषः भवतु। तर्हि किम् स्मृतिप्रमोषः भवति इति अप्रामाण्यं भवेत्। प्राभाकरमते अप्रामाण्यं नाम किम्? अयथार्थप्रवृत्तिहेतुत्वं। प्राभाकरमते अप्रामाण्यं नाम अयथार्थप्रवृत्तिहेतुत्वं। स्वरूपतः अप्रामाण्यं नास्ति। स्वरूपतः प्राभाकरमते अप्रामाण्यं नास्ति, अयथार्थप्रवृत्तिहेतुत्वं स्यात्। तस्मात् अवश्यम् अगृहीतग्राहित्वम् अङ्गीकर्तव्यम्। अनुमितेः अगृहीतग्राहित्वम् अङ्गीकर्तव्यम्। पर्वतो वन्यमान् इत्यनुमितेः अगृहीतग्राहित्वम् अङ्गीकर्तव्यम्। अवगतं वा? ननु अग्निविशेषस्य अगृहीतसम्बन्धस्य अननुमेयत्वात् सामान्यमेव अनुमेयम्, तच्च प्राग् अवगतमेवेति कथम् अगृहीतग्राहित्वम्। तत्र वदति अग्निविशेषस्य अगृहीतसम्बन्धस्य। तत्र अग्निविशेषः अगृहीतसम्बन्धः, अग्निविशेषः अगृहीतसम्बन्धः, सः अननुमेयः भवति। सामान्यमेव अनुमेयं भवति। तच्च प्राग् अवगतमेवेति कथम् अगृहीतग्राहित्वम्। तत्र भाट्टमतं प्रति पृच्छति, अरे पर्वतः वन्यमान् इत्यनुमितिः अगृहीतग्राहिणी इति भवता उच्यते। अग्निर्नाम कः? अग्निविशेषो वा अग्निसामान्यं वा? अग्निविशेषेण साकं सम्बन्धः न गृहीतः, व्याप्तिः न गृहीता। पर्वतीयवह्निना साकं व्याप्तिः गृहीता वा? पर्वतीयवह्नि एतावत्पर्यन्तं न दृष्टः किल। पर्वतीयवह्निना साकं व्याप्तिः न गृहीता। अवगतं वा? अतः पर्वतीयवह्निः अननुमेयः। इल्ल वह्निसामान्यं मया अनुमीयते इति चेत् वह्निसामान्यं सिद्धमेव। भवान् वह्निं सामान्यतः न जानाति वा? तदेव आहुः चार्वाकाः। विशेषे अनुगमाभावः, सामान्ये सिद्धसाध्यता, अनुमाभङ्गपङ्केऽस्मिन् निमग्ना वादिदन्तिनः। विशेषे अनुगमाभावः। अग्निविशेषे अनुगमः नास्ति, सम्बन्धग्रहणं नास्ति। अनुगमो नाम व्याप्तिग्रहः, सः नास्ति। व्याप्तिग्रहः नास्ति,
सामान्ये सिद्ध साध्यता नान अग्नि सामान्यं मया अनुमीयते इत्युक्ते सिद्ध साधनम् अग्नि सामान्यं भवता साधनीयं किं च अस्ति वा नास्ति अनुमा भंग पंके अस्मिन् अनुमा भंगः अनुमानस्य भंगः इति पंकः तत्र निमग्नाः वादिदन्तिनः वादिरूपाः दन्तिनः यानकेन पेरे गजाः गजास्तावत् तत्र निमग्नाः तत्र पंकः नाम साधारण पंकः नास्ति गजः निमज्जति इत्युक्तौ कीदृशः पंकः स्यात् किं भवति कावेरी यत्र संयुनक्ति तादृश प्रान्ते समुद्रतटे एतादृश पंकाः भवन्ति तस्य तमिळ् भाषायां पुदैकुळि इति नाम तत् उपरि दृश्यते चेत् किमपि न ज्ञायते तत्र पादः यदि अस्माभिः स्थाप्यते वयमेव अन्तः गताः भवेम गजाः अपि अत्र निमग्नाः भवेयुः गजा वयं गजाः कुत्र गजाः अपि निमग्नाः भवेयुः इति नैष दोषः तत्र अवगतस्यापि सामान्यस्य देशान्तर कालान्तर सम्बन्धस्य अगृहीतस्य ग्रहणाद् उपपन्नं प्रमेयत्वं स्पष्टं वदति अरे पर्वतोऽपि ज्ञातः वह्निरपि ज्ञात एव तयोः सम्बन्धः न ज्ञातः देशान्तरे वह्निर्ज्ञातः देशान्तरे कालान्तरे वह्निर्ज्ञातः अस्मिन् काले अस्मिन् देशे पर्वताख्य देशे वह्निसम्बन्धः ज्ञायते किल अयं नूतनः अतः अगृहीतग्राहित्वं भवति तत्र पक्षसम्बन्धमात्रात्मा इति न्यायपरिशुद्धौ वेदान्तदेशिकः पक्षसम्बन्धमात्रात्मा पक्षोऽपि ज्ञातः साध्यमपि ज्ञातमेव तयोः सम्बन्धः एव नूतनतया ज्ञायते इदमपि सम्यक् अस्माभिः ज्ञातव्यं तार्किकाणां रीतिः अन्या तार्किकमतम् अन्यादृशम् इति अवगतस्यापि सामान्यस्य वह्निसामान्यस्य देशान्तरकालान्तर सम्बन्धस्य अगृहीतस्य पर्वतरूपदेशान्तरस्य इदानीन्तन कालान्तरस्य सम्बन्धस्य अगृहीतस्य ग्रहणाद् उपपन्नं प्रमेयत्वं नूतन प्रमेयत्वं भवति इदञ्च अपरम् एकदेशिना वक्तव्यं पुनः प्राभाकरं न त्यजति तत्र सिंहावलोकनन्यायः इत्युच्यते स्वमतं तदा तदा वदति पुनः तस्य सविधे गच्छति केचन तथैव भवन्ति एकवारं पृष्टं चेत् न त्यजन्ति भवता कथम् एवम् उक्तमस्ति इति पुनः आगच्छन्ति युद्धार्थं केन प्रमाणेन धूमदर्शनस्य अग्निज्ञानहेतुत्वम् अवगम्यते केन धूमज्ञानम् अग्निज्ञानहेतुः इति भवता कथम् अवगम्यते इति तद् आनन्तर्यात् इति चेत् पश्यतु धूमदर्शनं वह्निज्ञानहेतुः इति त्वयापि स्वीकर्तव्यं कथं यत्र यत्र धूमः तत्र वह्निः इति व्याप्तिग्रहणकाले एव वह्निर्ज्ञातः इति किल भवान् वदति परन्तु तत्र इदम् अवगतमस्ति धूमदर्शनं वह्निज्ञानात् पूर्वम् अपेक्षितम् इति भवतापि अङ्गीकृतमस्ति अन्यथा यत्र यत्र धूमः तत्र वह्निः इति किमर्थं वदति यत्र यत्र धूमः तत्र वह्निः इति ज्ञानमेव किल तत्र वह्निमत्वज्ञानम् इति भवता उच्यते तर्हि धूमस्य पर्वते ज्ञानम् अपेक्षितम् इति किल भवता आशयः भवद्भिः ज्ञायते वा न वा तत्र धूमस्य धूमः पर्वते वर्तते वह्निरपि वर्तते इति ग्रहणं तर्हि धूमस्य ज्ञानम् अपेक्षितम् इति किल वदति धूमदर्शनस्य वह्निज्ञानं प्रति कारणत्वं केन प्रमाणेन अवगम्यते तदा आनन्तर्यात् इति न क्षन्तव्यं मया अन्यथा उक्तमस्ति तत्र यत्र यत्र धूमः तत्र वह्निः इति ज्ञानेनैव वह्निः अवगतः तथापि लिङ्गज्ञानेन लिङ्गज्ञानसहकारेण पर्वतः वह्निमान् इत्यनुमितिः भवति इति भवता उक्तम् अत एव स्मृतित्वं नास्ति अनुभवत्वम् इत्युच्यते किल अत एव स्मृतित्वं नास्ति इत्युक्तं किल लिङ्गज्ञानस्य वह्निज्ञानं प्रति लिङ्गज्ञानस्य वह्निज्ञानं प्रति कारणत्वं भवता कुत्र अवगतं लिङ्गज्ञानस्य कारणत्वम् अस्ति चेदेव स्मृतित्वं गच्छति अन्यथा स्मृतित्वे वक्तव्यं भवेत् इति चेत् आनन्तर्यात् तत्र वदति न तस्य संस्कारद्वारेणापि उपपत्तेः आनन्तर्यं तावत् आनन्तर्यम् अस्ति इति कृत्वा धूमदर्शनं वह्निज्ञानं प्रति कारणं च न मन्तव्यं धूमदर्शनं हि अस्तिपकदर्शनमिव धूमदर्शनं हि अस्तिपकदर्शनमिव
संबंधि संस्कार उद्बोधकं तावदेव तस्य वह्निज्ञान प्रति कारणत्वं न वक्तव्यं किल उदाहरणं वदामि हस्तिपकदर्शनेन हस्तिनः स्मरणं भवति किल तत्र स्मरणं प्रति कारणं किं संस्कार एव हस्तिपकदर्शनं नास्ति हस्तिपकदर्शनं तावत् संस्कार उद्बोधमात्रे चरितार्थं ततः परं एकसम्बन्धि ज्ञानस्य किमपि कार्यं नास्ति ज्ञातं वा तद्वत् लिङ्गदर्शनस्य संस्कारद्वारेणापि उपपत्तेः अत्र आनन्तर्यविषये भाष्यकारेण उक्तं न्यायभाष्यकारेण उक्तमस्ति अर्थतो ह्यसमर्थानाम् आनन्तर्यम् अकारणम् इति प्रसिद्धं वाक्यमिदं न्यायभाष्ये कालात्ययापदिष्ट कालातीतः इति सूत्रव्याख्याने उक्तमस्ति यस्य येनापि सम्बन्धः दूरस्थस्यापि तस्य सह अर्थतो ह्यसमर्थानाम् आनन्तर्यम् अकारणम् आनन्तर्यमात्रेण न भवति किल पश्यतु कश्चन विद्वान् अस्ति तस्य सविधे बहवः पठन्ति गृहे आगच्छन्ति पठन्ति गच्छन्ति पुत्रः अस्ति पुत्रः पार्श्वे वर्तते सर्वं पश्यन् अस्ति ततः सः विद्वान् इति भवति वा सर्वे आगत्य गताः सर्वे विद्वांसः जाता अयं विद्वान् कथं भवति न भवति तत्र तस्य पत्नी अस्ति बहुकालं श्रुतवती परन्तु तस्याः ज्ञानं न भवति किल आनन्तर्यं तु अकारणम् अन्यान्यपि कारणानि अपेक्षितानि अनुभवरूपत्वम् अनुपपन्नम् इति चेत् न स्मरणस्यापि तत्परामर्शप्रमोषेण अनुभव अभिमान उपपत्तेः भोः प्राभाकरः पृच्छति अनुमितिः अनुभवरूपा किल भवति अनुमितिः अनुभवरूपा भवति तदर्थमे मया लिङ्गज्ञानजन्यत्वं स्वीक्रियते तत्र अनुमितिः अनुभवरूपा इति सर्वेषाम् आशयः अनुभवरूपत्वम् अस्माभिः कथं समर्थयितुं शक्यते लिङ्गज्ञानजन्यत्वम् अस्ति चेदेव कर्तुं शक्यते अन्यथा केवलं गृहीतग्राहित्वं तत्र यत्र यत्र धूमः तत्र वह्निः इति व्याप्तिज्ञानमात्रजन्यत्वे पर्वतो वह्निमान् इत्यनुमितेः स्मृतित्वापत्तिः अनुभवत्वम् अनुभवसिद्धमस्ति इति चेत् तत्र वदति स्मरणस्यापि तत्परामर्शप्रमोषेण अनुभव अभिमान उपपत्तेः स्मरणमेव भवतु तत्परामर्शप्रमोषः स्मरण परामर्शप्रमोषः तत्र इदं स्मरणमेव परन्तु स्मरामि इति परामर्शस्तु प्रमुष्टः भवति अतः अस्माभिः अनुभवः इति अभिमन्यते अनुभव अभिमानः वर्तते अवगतुं वा वस्तुतः अनुभवत्वं तु असिद्धमेव प्रमाणाभावात् अनुभवत्वं तत्र नास्त्येव भवद्रीत्या उच्यमानायामनमितो अनुभवत्वम् असिद्धमेव न हि अग्निज्ञानस्य अनुभवत्वे प्रत्यक्षम् अन्यद्वा प्रमाणमस्ति इदम् अग्निज्ञानम् अनुभवः इति त्वया उच्यते प्राभाकरेण तत्र प्रत्यक्षं प्रमाणमस्ति वा अन्यद्वा प्रमाणमस्ति वा अस्ति तु स्मृतिप्रमोषत्वे स्मृतिप्रमोषः इति अंशे तत्र स्मृतिप्रमोषः इति विषये तु प्रमाणमस्ति अस्ति कुतः पश्यतु संस्कारः वर्तते संस्कारस्य उद्बोधकं वर्तते संस्कारजन्यत्वं वर्तते स्मृतित्वं वक्तुं शक्यते परन्तु इयं स्मृतिः प्रमुष्टा भवति न परामृश्यते इति अथ स्मृतिप्रमोषत्वे बाधकं स्यात् स्मृतिप्रमोषत्वे बाधकं भवति न च अग्निज्ञानस्य तदस्ति इत्यतः न स्मृतिप्रमोषः इत्युक्तौ बाधकं भवति अग्निज्ञानस्य न तदस्ति स्मृतिप्रमोषः इत्यत्र बाधकं नास्ति अतः न स्मृतिप्रमोषः यत्र कुत्रापि स्मृतिप्रमोषः अस्माभिः उच्यते चेत् स्मृतिप्रमोषः यत्र कुत्रापि वक्तव्यश्चेत् तत्र बाधकं स्मृतिप्रमोषः उच्यते अहं पुनः वदामि अनुमितिः पर्वतो वह्निमान् इत्याकार इयं तु स्मृतिरेव इति भाट्टः आक्षिपति प्राभाकरः वदति अनुभवः एव इति वदति भाट्टः वदति स्मृतिप्रमोषः स्वीक्रियताम् इति तत्र प्राभाकरः वदति स्मृतिप्रमोषश्चेत् बाधकं वक्तव्यं
भाट्टेन स्मृतिप्रमोष इति मम उपरि उच्यते किल, बाधकं वदतु। परन्तु अग्निज्ञानस्य स्मृतिप्रमोषः इत्यत्र बाधकं वक्तव्यं। स्मृतिप्रमोषत्वे बाधकं स्यात्। स्मृतिप्रमोषत्वे स्मृतेः प्रमोषः इति उच्यते चेत् तत्र बाधकं स्यात्। बाधकं स्यात् इत्यस्य कोऽर्थः? स्मृतिप्रमोषपक्षः भाट्टानाम् आरोपः स्मृतिप्रमोषः इति। तत्र बाधकं वक्तव्यं। किं भवति? स्मृतिप्रमोषः चेत् बाधकं वक्तव्यं। कथम् इति चेत् पर्वतो न वह्निमान् इति बाधकज्ञानं वक्तव्यं। स्मृतिप्रमोषः यदि स्वीक्रियते तर्हि बाधकज्ञानं वक्तव्यं। यथा इदं रजतम् इत्यत्र स्मृतिप्रमोष स्वीक्रियते, कुतः? नेदं रजतम् इति बाधकज्ञानम् अनुवर्तते। तद्वत् पर्वतः न वह्निमान् इति बाधकज्ञानं तु नास्ति। न च अग्निज्ञानस्य तद् अस्ति, बाधकं न च अस्ति। अतः न स्मृतिप्रमोषः इति चेत्, इति सः वदति। कः? प्राभाकरः वदति। न स्मृतिप्रमोषस्यापि अबाधदर्शनात्। यत्र यत्र स्मृतिप्रमोषः भवति तत्र बाधः वक्तव्यः इति कोऽपि निर्बन्धः नास्ति। यत्र यत्र स्मृतिप्रमोषः तत्र बाधः वक्तव्यः इति कोऽपि निर्बन्धः नास्ति। मणिप्रभादर्शिनः मणिबुद्ध्यस्तावत् स्मृतिप्रमोष एव। तत्र मणिप्रभा अतिप्राचीन दृष्टान्तः। तत्र अतिप्राचीनग्रन्थेषु भाष्यादिषु वर्तते। मणिप्रभां कश्चित् पश्यति, तत्र मणिबुद्धिः भवति, मणेः प्रभा भवति। प्रभां मणिबुद्ध्या अयं तु प्रवर्तते। हस्तं प्रसारयति। प्रसृतः हस्तः मणिं गृह्णाति। संवादि ब्रह्मस्थले भवति। संवादि तत्र अद्वैतिभिः उक्तमस्ति, विशिष्टाद्वैतिभिः। वेदान्तदेशिकैः तत्त्वमुक्ता किल, रत्नांशौ रत्नबुद्ध्या विधिरनवगते रत्र एव प्रवृत्तिम् इति उच्यते तैः। खण्डनम् अन्यथाख्यादिखण्डने उच्यते, परन्तु मणिकारः समर्थः, सर्वस्यापि समाधानं तेन उक्तमस्ति। अहं तु तटस्थरीत्या एव चिन्तयामि। मम रीतिः एवमेव वर्तते सर्वथा। सिद्धान्ते बहु रुचिः भवति, बहु आस्था भवति। अहं तु मम तथैव। परन्तु यत्र कुत्रापि युक्तयः भवन्ति चेत् तद् अद्वैते वा भवतु, विशिष्टाद्वैत वेदान्ते वा भवतु, अन्यत्र वा भवतु, समीचीनाः युक्तयः सन्ति चेत् अस्माभिः तत्र अनुभवः कर्तव्यः। तत्र तु इदं कथम् इति न वक्तव्यम्, अनुभोक्तव्यं। तत्र मणिकारः वदति, परन्तु तदेव तत्र किं भवति? युक्तं तदुपरि कोटिर्नास्ति इति न वदामि। यदुपरि कोटिः तैः उक्ता इति, नैयायिकैः उक्ता इति तावदेव अहं वदामि। तस्यापि समाधानं भवति। तर्काप्रतिष्ठानादि इत्युच्यते खलु। परमसिद्धान्तः यः भवति तस्य ये अद्वैतिनः भवन्ति तेषां ब्रह्म सत्यं जगन्मिथ्या, तस्य चलनं न भवति। अस्माकं यः परमसिद्धान्तः वर्तते तत्र शरीरभावः, तत्र तु अस्माकं निष्ठा भवति, अप्रकम्प्या निष्ठा भवति। परन्तु युक्तिविचारे तावत् तथैव स्थीयते चेत् ज्ञानं न वर्धते किल। अस्तु, अनावश्यकं। तत्र मणिप्रभादर्शिनः मणिबुद्धिर्भवति। गङ्गेशोपाध्यायस्य तत्त्वचिन्तामणिग्रन्थः भवति। तत्र अस्माभिः तत्र कश्चन परिश्रमः कृतः, परन्तु परिश्रमः कृतः चेत् बहु स्वल्पपरिश्रमः। सम्पूर्णग्रन्थः द्विवारं दृष्टश्चेदपि तर्कताण्डवं पश्यामश्चेत् तत्रत्य खण्डनानि दृश्यन्ते चेत् कदाचित् बहु अद्भुतखण्डनं वर्तते इत्येव भाति। यत्र वैशिष्ट्यम् अस्माभिः तत्र तटस्थदृष्ट्या अनुभोक्तव्यं वर्तते। अन्यथा प्राचीनः तथैव आसन्। तत्र वेदान्तदेशिकग्रन्थेषु सर्वत्र तत्त्वमुक्तकलापे सर्वार्थसिद्ध उदयनाचार्य पंक्तयः तथैव स्थापिताः वदन्ति च। तथा आदरः पूर्वाचार्याणां विषये। उदयनाचार्यः किं तत्र एतेषाम् आचार्याः वा न, यत्र यत्र समीचीनं वर्तते स्वीकर्तव्यं। शास्त्रदीपिकां पश्यन्तु। शास्त्रदीपिका तु अद्वैतस्य खण्डनमेव वर्तते।
परन्तु प्राचीनाः सर्वेपि तत्र प्रसिद्धाः आचार्याः शास्त्रदीपिकाम् अनुसृत्य एव ग्रन्थं लिखितवन्तः। स्वसिद्धान्तः अन्यः, शास्त्रम् अन्यत्। स्वसिद्धान्ते तु निष्ठा अपेक्षिता। अस्तु, अत्र मणिप्रभादर्शी कश्चन पुरुषः, तस्य मणिबुद्धिः भवति। इयं बुद्धिः भ्रान्तिः किल, अन्यथाख्यादिरीत्या भ्रान्तिः, तत्र स्मृतिप्रमोष एव। मणिः तेन न दृष्टः किल, तत्र अन्यथा विपरीतख्यातिप्रसङ्गात् मणिबुद्धिस्थले तन्मणिः इत्येव स्मृतिः त्वया स्वीकर्तव्या। न मणिप्रभायां मणित्वबुद्धिः इति भवता उच्यते चेत् अन्यथा ख्यातिः त्वया स्वीकृता भवति। मणिप्रभायां मणित्वबुद्धिः स्वीकृता चेत् भ्रान्तिः स्वीकृता भवति, भ्रान्तिः स्वीकृता भवति, एवं किल। अतः किं कर्तव्यं, रजतवत् रजतस्थले इव स्मृतिप्रमोषः भवतापि स्वीकर्तव्यः। अतः स्मृति यत्र यत्र स्मृतिप्रमोषः उच्यते तत्र बाधकं भवति इति निर्बन्धो नास्ति। भवता एव उक्तं किल इदानीं संवादिभ्रमः, तत्र तु बाधकदर्शनं नास्ति। अथ च प्रवृत्तस्य मणिलाभात् न बाधकमस्ति, तदेव वदति। प्रवृत्तः पुरुषः, तस्य मणिः लब्धः, अतः बाधकं नास्ति। तस्मात् स्मृतिरेव अनुमानमिति अप्रामाण्यापत्तिः। तन्मणिः इति स्मृतिः स्वीकर्तव्या, तत्र तत्तांशस्य प्रमोषः स्वीकर्तव्यः। तर्हि किम् आयाति भवतां मते? भवतां मते मणिज्ञानम् इव प्रकृतेऽपि पर्वतो वन्यमान् इति अनुमानम् अप्रमाणं स्यात् स्मृतिरूपत्वात् अप्रमाणत्वापत्तिः। सरि, अस्तु, पुनः पुनः प्राभाकरमतं खण्ड्यते। स्वमतं किञ्चित् वक्तव्यं किल। कथञ्च गृहीतग्राहित्वम् अनुमानस्य नास्ति इति वदति। कथम्? अत्यन्त अपरिदृष्टे देशे काले च अग्निः अनुमीयते। स केन प्रमाणेन प्राग् अवगतः? अत्यन्त अपरिदृष्टे देशे काले च अग्निः अनुमीयते। स देशः, सः कालः पूर्वं कथं ज्ञातः? न प्रत्यक्षेण, तस्य विद्यमानोपलम्भनत्वात्। प्रत्यक्षं तावत् वर्तमानमेव गृह्णाति, न च अन्येन केनचित्, अन्येन प्रमाणे। इदानीम् अनुमानविषये एव इदानीं विचारः क्रियते। अनुमानेन स कालः स देशः ज्ञातः इति वक्तुं न शक्यते। अनुमानविषये एव प्रधानप्रश्नः कृतः। किञ्च अग्निधूमयोः मिथः सम्बन्धः देशकाल अनवच्छिन्नः प्रत्यक्षेण अवगत इत्येतावदेव भवान् ब्रवीति। न च एतावता देशान्तरकालान्तरसम्बन्धः अग्नेरवगतः भवति। तस्मात् अग्निहितग्राह्येव अनुमानम्। अग्निः धूमश्च, तयोः मिथः सम्बन्धः, तयोः परस्परं सम्बन्धः देशकाल अनवच्छिन्नः। नाम सामान्यतः इति उच्यते किल। सामान्यतः वह्निधूमयोः सम्बन्धः गृहीतः इति एतावत्पर्यन्तम् उक्तं किल। यत्र यत्र धूमः तत्र तत्र वह्निः इत्यत्र सामान्यतः वह्निधूमयोः सम्बन्धः अवगतः। अस्मिन् देशे अस्मिन् काले इति तु नावगतम्। अस्मिन् देशे अस्मिन् काले इति नावगतम्। तत्र किञ्च अग्निधूमयोः मिथः सम्बन्धः देशकाल अनवच्छिन्नः प्रत्यक्षेण अवगतः इति भवता उच्यते। तावता देशान्तरे कालान्तरे अग्नेः सम्बन्धः अवगतो भवति वा? सामान्यतः यत्र यत्र अग्निः धूमः अस्ति तत्र वह्निरस्ति इति ज्ञातं। यत्र काञ्चीपुरे, श्रीरङ्गे, काश्यां, गोकर्णे यत्र यत्र धूमः अस्ति तत्र तत्र वह्निः अस्ति इति नावगतं किल। तथा नावगतं किल इति भवता उच्यते। मया किम् उच्यते? पर्वतरूपे देशे अस्मिन् काले वह्निरस्ति इति अनुमीयते इत्युच्यते। गृहीतग्राहित्वं कथं भवता आपाद्यते? इदं तु नूतनमेव किल। किमत्र अगृहीतं वदति, पश्यतु। अग्निसामान्यं तावद् गृहीतमेव। सामान्यतः अग्नित्वविशिष्टं जानाति, अनन्तरम् अग्नित्वविशिष्टं जानाति। पर्वतोऽपि प्रत्यक्षेण अवगतः, समीपस्थेन पर्वतोऽपि प्रत्यक्षेण अवगतः। अग्निविशिष्टस्तु पर्वतः न केनापि अवगतः इति सः अनुमेयो भवति। तत्र च प्राप्ताप्राप्तविवेकेन सम्बन्धमात्रं प्रमेयम् अवशिष्यते। प्राप्ताप्राप्तविवेकन्यायः इति अस्ति किल। पर्वतः प्राप्तः, प्राप्तो नाम ज्ञातः, पर्वतः प्राप्तः, अग्निश्च प्राप्तः, तयोः सम्बन्धस्तु अप्राप्तः। तर्हि प्रमेयं किमस्ति? पर्वतवह्निसम्बन्धः इति। इदं सर्वं तु गृहीत्वा स्थापनीयं। नैयायिकः एवं न वदति। नैयायिकः वह्निरेव अनुमीयते इति वदति। नैयायिकः वह्निरेव अनुमीयते इति वदति। यथा च इदानीं मीमांसकदृष्टान्तः।
वह्निरेव अनुमीयते इति वदन्ति किल। पर्वतो वह्निम् तत्र पर्वतांशे इति अन्वयितुं नास्ति तत्र। पर्वतांशे अनुमीयत्वं नास्ति, वह्निरेव अनुमीयते। यथा तद् उच्यते वह्निरनुमितः इति किल प्रयोगः अस्ति, पर्वत अनुमितः इति प्रयोगः अस्ति, वह्निः अनुमितः इत्येव प्रयोगः अस्ति। तत्र उदाहरणं वदति, पश्यतु, मीमांसान्यायः दध्ना जुहोति इत्यस्ति। तत्र दध्ना जुहोति, तत्र होमः विधीयते, विधाने वा अनुवादे वा यागः करणमिष्यते, तत्समीपे तृतीयान्तस्तद्वाचित्वं न मुञ्चति। सर्वत्रापि धात्वर्थस्यैव करणत्वं। दध्ना जुहोति, दधि विशिष्टेन होमेन इष्टं भावयेत्, दधि विशिष्टेन होमेन इष्टं भावयेत् इति वक्तव्यम्। एवं किल वक्तव्यं। परन्तु होमस्तु प्राप्तः, अग्निहोत्रं जुहोति इति वाक्येन होमः प्राप्तः, अग्निहोत्रं जुहोति इति वाक्येन होमः प्राप्तः किल। तर्हि विधिः, तर्हि प्राप्तविवेकन्यायेन अयं विधिः दध्नी भवति, दधिमात्रम् अत्र विधीयते, तदेव किल अप्राप्तं। होमस्तु प्राप्तः। लोहितोष्णीषाः ऋत्विजः प्रचरन्ति, लोहित उष्णीषाः ऋत्विजः प्रचरन्ति अभिचारयागे। तत्र लोहित उष्णीषाः नाम ऋत्विजां प्रचारः प्रसिद्धः। प्रचारो नाम कर्मकरणं, कार्यकरणं। लोहितोष्णीष विशिष्टाः ऋत्विजः इत्युक्तौ, तत्र लोहितोष्णीषः अप्राप्तः, विधीयते लोहितोष्णीषाः ऋत्विजः इति अंशः विधीयते। अनन्तरं लोहित्यमपि उष्णीषोऽपि प्राप्तश्चेत् लौहित्यमात्रं विधीयते इत्यपि वर्तते। परन्तु विशेषणमात्रे पर्यवस्यति इत्यत्र उदाहरणं सामान्यतः लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इत्येव उच्यते। अस्तु, अन्यदपि अत्र वदति, पश्यतु, विशेषणविशेष्ययोस्तु प्राप्तत्वात् यजुर्युक्तं रथम् अध्वर्यवे ददाति इति वत् सम्बन्धविषयं भवति। भोः, दध्ना जुहोति इति उदाहरणं सर्वांशे न भवति, तत्र विशेषणं विधीयते, विशेषणम् अप्राप्तं। पर्वतो वह्निमान् इत्यत्र विशेषणं वह्निः प्राप्तः, पर्वतोऽपि प्राप्तः, तदुदाहरणं कथं भवति इति पृच्छति चेत् ज्ञायते वा प्रश्नः। दध्ना जुहोति इत्यत्र दधि विधीयते इति वक्तुं शक्यते, दधि विशेषणं, दधि विशिष्ट होमे दधि विशेषणम् इति चेत् तत्र वदति यजुर्युक्तं रथम् अध्वर्यवे ददाति इति उदाहरणम्। इदं तु कुत्रचित् अन्ते वर्तते, दशमाध्याये एव कुत्रचित् वर्तते। इन्द्रस्य वज्रोऽसि वार्त्रघ्नः इति मन्त्रः यजुशब्देन उच्यते। इन्द्रस्य वज्रोऽसि इति यजुः। यजुर्युक्तं रथम् अध्वर्यवे ददाति, तत्र रथोऽपि प्राप्तः, तत्र अवभृतः वर्तते किल, अवभृते रथः भवति, दम्पत्योः, यजमान दम्पत्योः, सः रथः वर्तते। वाजपेयी याग अन्ते ये वाजपेयी यागे यजुर्युक्तं रथं वाजपेयी यागान्ते भवति वा, क्षन्तव्यं, मया भ्रमेण उक्तं। नहीं, तदेव अभिचारयाग इति मया उक्तम् अत्र। अभिचारयागे इति तु तद्विषये ऋत्विजः प्रचरन्ति इत्यत्र तद् उक्तमस्ति। अयं तु अभिचारयागविषयकः नास्ति। दशमाध्याये वर्तते इदं। तत्र रथः भवति, अवभृते रथः भवति, रथं ददाति अध्वर्यवे, रथोऽपि प्राप्तः, यजुः अपि प्राप्तं, तयोः सम्बन्धः यजुर्युक्तं रथं ददाति, दानमपि प्राप्तं, प्राकाशावध्वर्यवे ददाति, अध्वर्ये दानं तावत् प्राप्तमेव, दानं प्राप्तं, रथोऽपि प्राप्तः, यजुरपि प्राप्तं, यजुर्युक्त रथः, यजुर्योगः एव अप्राप्तः इति उच्यते। इति इतः परम् अनुमान अवयव निरूपणं भवति।